एवं प्रमाणज्ञानं स्वप्राग्भावव्यतिरिक्त स्वविषय आवरण स्वनिवर्त्य स्वदेशगत वस्तुअन्तरपूर्वकम् अप्रकाशित अर्थप्रकाशकत्वात् अंधकारे प्रथमोत्पन्न प्रदीप प्रभावत इत्यनुमानं मानम् अस्ति। अत्र च प्रमाणज्ञानं वस्तुअन्तरपूर्वकम् इत्युक्ते पश्यतु प्रमाणज्ञानं पक्षः प्रमाणज्ञानं वस्तुअन्तरपूर्वकम् इत्येव उक्ते। स्वप्रागभावव्यतिरिक्तत्व स्वविषय आवरणत्व स्वनिवर्त्यत्व स्वदेशगतत्व एतच्चतुष्टय विशेषण कृत्यं किम् इति उच्यते। तत्र किमस्ति प्रमाणज्ञानं वस्तुअन्तरपूर्वकम् इत्येव अस्ति। स्वप्रागभावेन सिद्धसाधनता भवति। नाम वस्तुअन्तरम् इत्युक्ते प्रागभावः तत्पूर्वकत्वं प्रमाणज्ञाने भवति इति कृत्वा सिद्धमेव इति सिद्धसाधनता स्यात्। सत्यं किल? सिद्धसाधनता परिहारार्थं स्वप्रागभावव्यतिरिक्त प्रमाणज्ञानं प्रागभावपूर्वकं भवत्येव किल? प्रमाणज्ञानस्यापि कश्चन प्रागभावः अस्ति किल? प्रमाणज्ञानप्रतियोगिकप्रागभावः प्रमाणज्ञान उत्पत्तेः प्राक् विद्यमानः। प्रमाणज्ञानात् पूर्वं विद्यमानः कश्चन प्रागभावः अस्ति। प्रमाणज्ञानस्यैव सः प्रागभावः। एवञ्च तत्पूर्वकत्वं प्रमाणज्ञानस्य वर्तते इति कृत्वा सिद्धसाधनता भवति। तत्परिहारार्थं प्रागभाव अतिरिक्तत्वविशेषणं वस्तुअन्तरे वक्तव्यम्। एवञ्च स्वप्रागभावव्यतिरिक्तवस्तुअन्तरपूर्वकत्वम् इत्युक्तं भवति। पश्यतु तन्निवृत्त्यर्थं स्वप्रागभावव्यतिरिक्तेति पदं सिद्धसाधनता निवृत्त्यर्थम् इत्यर्थः। तथापि स्वप्रागभावव्यतिरिक्त स्वजनकसामग्र्याः सिद्धसाधनं स्वजनकसामग्र्या सिद्धसाधनं। पश्यतु केवलं स्वप्रागभावव्यतिरिक्तवस्तुअन्तरपूर्वकत्वं साध्यमिति यदि उच्यते तर्हि प्रमाणज्ञानस्य सामग्रीभूतानि सन्ति किल? इन्द्रियादीनि वा वेदवाक्यानि वा सन्ति किल? एवञ्च तादृशसामग्रीपूर्वकत्वमेव प्रमाणज्ञाने वर्तते इति कृत्वा स्वप्रागभावव्यतिरिक्त वस्तुअन्तर इत्युक्ते सामग्री तत्पूर्वकत्वं सिद्धमेव इति कृत्वा पुनः सिद्धसाधनता। तत्परिहारार्थं स्वजनकसामग्र्या सिद्धसाधन परिहारार्थं स्वविषय आवरण इति पदम् उक्तम्। सामग्री या भवति सा स्वविषय आवरणभूता न भवति। प्रमाणजनकसामग्र्याः स्वविषय आवरणरूपत्वं नास्ति। स्वविषय आवरणीभूतवस्तुअन्तरमेव ग्राह्यम्। सामग्रीपदेन स्वविषय आवरणीभूतवस्तु न भवति इति कृत्वा स्वविषय आवरणीभूत वस्तुअन्तरम् इत्युक्ते स्वजनकसामग्री न भवति इति तद्व्यावृत्तिर्भवति। तस्मात् सिद्धसाधनता नास्ति। एवञ्च स्वप्रागभावव्यतिरिक्त स्वजनकसामग्र्या सिद्धसाधनं तन्निवर्त्यर्थं स्वविषय आवरण इति पदम् उक्तम्। एवञ्च साध्यं किं जातम् इदानीं स्वप्रागभावव्यतिरिक्त स्वविषय आवरण वस्तुअन्तरपूर्वकम् इति जातम्। ज्ञायते वा? उत्तरत्र तथापि अदृष्टेन सिद्धसाधनं भवति। तन्निवृत्त्यर्थं स्वनिवर्त्य इति पदं पश्यतु। इदानीं स्वप्रागभावव्यतिरिक्तं स्वविषय आवरणं वस्तुअन्तरं यत् इत्युक्ते अदृष्टं पुण्यपापादिकम्। अदृष्टस्यापि कार्यसामान्यं प्रति कारणत्वम् अङ्गीकृतं नैयायिकैः। एवञ्च अदृष्टस्यापि तत्पूर्वकत्वम् अस्ति इति कृत्वा अदृष्टमादाय सिद्धसाधनता स्यात्।
ज्ञायते किल? एवं स्वविषय आवरणत्वं वर्तते। कार्यसामान्यं प्रति कारणत्वादेव आवरणत्वम् अंगीक्रियते। आवरणत्वं नाम किं? प्रतिबन्धकत्वम् इत्यर्थः। प्रतिबन्धकत्वं नाम किं? स्वविषय प्रतिबन्धकत्वम् इत्युक्ते कार्यसामान्यं प्रति तस्य कारणत्वात् प्रतिबन्धकारणत्वमपि वर्तते इत्यर्थः। प्रतिबन्धकारणं किमपि कल्पनीयं किल? अदृष्टस्य कार्यसामान्यं प्रति प्रतिबन्धकत्वात् स्वविषय आवरणत्वमपि भवति, प्राग्भावव्यतिरिक्तत्वं च वर्तते एव इति कृत्वा तत्पूर्वकत्वमादाय सिद्धसाधनता भवति इत्याशयः। तत्परिहारार्थं स्वनिवर्त्य इति वक्तव्यम्। एवञ्च साध्यं किं जातं? स्वप्रागभावातिरिक्तं स्वविषयावरणं स्वनिवर्त्यं यद्वस्त्वन्तरं तत्पूर्वकत्वम् इति साध्यं जातम्। इदानीम् अदृष्टस्य स्वनिवर्त्यत्वं नास्ति। नाम प्रमाणज्ञानेन अदृष्टं निवर्त्यं न भवति इत्यर्थः। अदृष्टस्य तन्निवर्त्यत्वे प्रमाणं नास्ति। ज्ञायते वा? एवञ्च स्वनिवर्त्यपदेन अदृष्टव्यावृत्तिः, स्वविषय आवरणपदेन सामग्रीव्यावृत्तिः, स्वजनकसामग्रीव्यावृत्तिः भवति। स्वप्रागभाव इत्युक्त्या प्रागभावव्यावृत्तिः, स्वप्रागभावव्यतिरिक्तत्वविशेषणेन प्रागभावव्यावृत्तिः भवति। एवञ्च स्वप्रागभावव्यतिरिक्तं स्वनिवर्त्यं स्वविषय आवरणं यद्वस्त्वन्तरं तत्पूर्वकत्वम् इति साध्यमुक्तं भवति। ज्ञायते वा? अर्थान्तरनिवृत्तये आत्माश्रित अज्ञानसिद्धये च स्वदेश इति पदम्। पश्यतु, आत्माश्रित अज्ञानसिद्धिः इष्टा मायावादिनां। कीदृश अज्ञानसिद्धिरिष्टा? सिद्ध्यत अज्ञानम् आत्माश्रिततयैव सिद्ध्यत इति तेषाम् आशयः अस्ति। आत्माश्रितत्वेनैव अज्ञानस्य सिद्धिः मायावादिनाम् इष्टा। तस्मादेव स्वदेशगत इति उक्तम्। स्वदेशगत वस्त्वन्तरपूर्वकत्वम्। तेन किं भवति? स्वपदेन प्रमाणज्ञानं स्वीक्रियते। स्वदेशगत इत्यत्र स्वदेशः आत्मा भवति। प्रमाणज्ञानस्य आश्रयः देशः इत्युक्ते आत्मरूपदेशः। तत्रैव अज्ञानमपि वर्तते इति साधनीयमस्ति। तस्मादेव स्वदेशगत इति उक्तम्। इष्टसाधनाय इदं पदं स्वदेशगत इति। अर्थान्तरवारणाय इत्यपि वर्तते किल अत्र। तस्य को अर्थः इति चेत् स्वदेशगत इति पदाभावे केवल स्वप्रागभावव्यतिरिक्तं स्वनिवर्त्यं स्वविषय आवरणरूपं यद्वस्त्वन्तरं तत्पूर्वकत्वम् इत्येव उक्ते अर्थान्तरता अपि भवति। कथम् अर्थान्तरता इति चेत् ज्ञानविषये ज्ञाततावत् अज्ञानविषयेपि अज्ञातता अस्ति इति तत्पूर्वकत्वमादाय अर्थान्तरता इत्यर्थः इति मन्त्रालयप्रभुपादानाम् आशयः। तत्र किमस्ति? ज्ञानविषये भाट्टैः ज्ञातता अंगीक्रियते। ज्ञायते किल? पूर्वमुक्तं पाठकाले मया। एवम् अज्ञानविषयेपि अज्ञातता अस्ति इति तेषाम् आशयः। अज्ञानविषयेपि काचन अज्ञातता इति अस्ति इति। अतिरिक्तोऽयं विचारः मन्त्रालयप्रभुपादैः लिखितः।
एवञ्च अज्ञानविषये अज्ञातता अस्ति, तादृश अज्ञातता पूर्वकत्वं प्रमाणज्ञानस्य भवति इति कृत्वा तमादाय अर्थान्तरता भवति, स्वनिवर्त्यं भवति। न न न स्वदेशगतं न भवति, स्वदेशगतं न भवति, विषयगतं। ज्ञातता विषयगता भाट्टमते। एवमेव काचन अज्ञातता इति वर्तते इति स्वीकृत्य, एवमेव काचित् अज्ञातता इति वर्तते इति स्वीकृत्य विषयगताम् अज्ञातताम् आदाय तत्पूर्वकत्वम् अस्ति इति कृत्वा अर्थान्तरता। तत्परिहारार्थं स्वदेशगता इति ज्ञायते वा? एवञ्च स्वदेशगत इत्यस्य कृत्यद्वयम् उक्तम्। किम्? एकम् आत्माश्रित अज्ञानसिद्धिः, एवम् अर्थान्तरता निवृत्तिश्च। एवञ्च अर्थान्तरता निवृत्त्यर्थम् आत्माश्रित अज्ञानसिद्ध्यर्थं च स्वदेशगत इति विशेषणं वस्त्वन्तरे उपात्तम् इत्यर्थः। एवञ्च स्वप्रागभाव अतिरिक्तं स्वविषयरूपं स्वविषय आवरणरूपं स्वनिवर्त्यरूपं स्वदेशगतं यद्वस्त्वन्तरं तत्पूर्वकत्वं प्रमाणज्ञाने साध्यते। एवञ्च एतादृश वस्त्वन्तरपूर्वकत्व साधनेन प्रमाणज्ञाननिवर्त्यं किञ्चित् वस्तु सिद्ध्यति किल, अनेन अनुमानेन तद्वस्तु अज्ञानमेव इति मायावादिनाम् आशयः। तस्मात् एतदनुमानम् अज्ञानविषये प्रमाणं भवति इति ज्ञायते वा? इदानीं टीकाकृत्पादैः उच्यते न अनेन अनुमानेन त्वदभिमत अज्ञानसिद्धिः। पश्यतु, अनेन अनुमानेन त्वदभिमत अज्ञानसिद्धिर्न भवति। कुतः? जडे अज्ञान अनभ्युपगमेन अंतःकरणवृत्तिलक्षण प्रमाणज्ञानानां तथाविध वस्तुपूर्वकत्व अभावेपि हेतोः तत्र सद्भावात् अनैकान्तिकत्वात्। पश्यतु, इदानीं भवदुक्त अनुमानस्य व्यभिचारः भवति। कथं व्यभिचारः? कुत्र व्यभिचारः उपपाद्यते? कथं? जडे अज्ञान अनभ्युपगमेन। जडे अज्ञानमस्ति वा? एवञ्च जडे अज्ञान अनभ्युपगमेन अंतःकरणवृत्तिलक्षण प्रमाणज्ञानानां, पश्यतु, अंतःकरणवृत्तिलक्षण प्रमाणज्ञानानाम् अंतःकरणवृत्तिलक्षणत्वं कथम्? अंतःकरणपरिणामित्वात्। अंतःकरणवृत्तिलक्षण प्रमाणज्ञानानां तथाविधवस्तुपूर्वकत्व अभावे अपि, तथाविधवस्तुपूर्वकत्वम् इत्युक्ते प्रकृत साध्यभूत स्वप्रागभाव व्यतिरिक्त स्वविषय आवरण स्वनिवर्त्य वस्तुपूर्वकत्व अभावेपि कस्य? प्रमाणज्ञानानाम् अंतःकरणवृत्तिलक्षण प्रमाणज्ञानानां तथाविध वस्तुपूर्वकत्व अभावेपि हेतोः तत्र सद्भावात्। भवदुक्त हेतु कः? अर्थप्रकाशकत्वम्। अप्रकाशित अर्थप्रकाशकत्वरूप हेतुः प्रमाणज्ञाने वर्तते। परन्तु भवद्भिः जडे अज्ञानं न अंगीक्रियते। जडे अज्ञानं भवद्भिः नांगीक्रियते। पश्यतु, जडे अज्ञानं नांगीक्रियते, परन्तु प्रमाणज्ञानम् अंतःकरणलक्षणरूपं वृत्तिलक्षणरूपम् अस्ति। समीचीनतया पश्यतु, प्रमाणज्ञानम् अंतःकरणपरिणामिरूपं वर्तते। अंतःकरणं जडः, जडरूप अंतःकरणवृत्ति प्रमाणज्ञानं किल। जडरूप अंतःकरणवृत्ति प्रमाणज्ञानं जडे वर्तते इति आशयः। अज्ञानं भवता जडे नांगीक्रियते।
ज्ञायते वा न उच्यते इदानीं भवद्भिः किम् उक्तं स्वदेशगतवस्त्वन्तरपूर्वकत्वम् इति साध्यम् उक्तं स्वदेश इत्यनेन कः स्वीकर्तव्यः स्वदेशगतवस्त्वन्तर इत्यत्र स्वदेश इत्यनेन स्वीकर्तव्यः कः तत्र अज्ञानं नास्ति प्रमाणज्ञानाश्रयम् अन्तःकरणं भवति परन्तु तत्र अन्तःकरणे जडरूप अज्ञानं नास्ति एवञ्च यत्र प्रमाणज्ञानं वर्तते अन्तःकरणे तत्र अज्ञानं न अङ्गीकृतं भवद्भिरेव यतोहि भवद्भिः अज्ञानस्य जडे अनङ्गीकारात् जडे अज्ञानं नास्ति तथाविध वस्तुपूर्वकत्व अभावेपि प्रमाणज्ञानानां अप्रकाशित अर्थप्रकाशकत्व रूप हेतुसद्भावात् किं भवति साध्यं नास्ति प्रमाणज्ञाने अन्तःकरणवृत्तिरूपत्वात् पश्यतु समीचीनतया पश्यतु प्रमाणज्ञाने अन्तःकरणवृत्तिरूपत्वम् अस्ति वा न वा उपपाद्यते एवञ्च प्रमाणज्ञानरूप अन्तःकरणवृत्ति परिणामरूपे अज्ञानरूपवस्त्वन्तरपूर्वकत्वं नास्ति कुतः नास्ति वेरी गुड अंतःकरणरूप जडे अज्ञानं नास्ति एवञ्च प्रमाणज्ञानं यत्र वर्तते तत्रैव अज्ञानं वर्तते इति तेषाम् आशयः आसीत् परन्तु प्रमाणज्ञानम् अन्तःकरणवृत्तिलक्षणरूपत्वात् अन्तःकरणे जडे वर्तते तत्र तु वस्तुपूर्वकत्वरूपसाध्यं नास्ति कुतः अज्ञानस्य जडे अनङ्गीकारात् तर्हि साध्यं नास्ति अप्रकाशित अर्थप्रकाशकत्वरूप हेतुः वर्तते एवञ्च प्रमाणज्ञाने अप्रकाशित अर्थप्रकाशकत्वरूप हेतुरस्ति प्रमाणज्ञानम् अन्तःकरणे वर्तते तत्र अज्ञानं नास्ति इत्युक्ते वस्तुन्तरपूर्वकत्वरूप साध्यं नास्ति हेतुश्च वर्तते इति अनैकान्तिकता ज्ञायते वा एवमेव वक्तव्यं जडे अज्ञानानभ्युपगमेन अन्तःकरणवृत्ति लक्षण प्रमाणज्ञानानां तथाविध वस्तुपूर्वकत्व अभावेपि हेतोः तत्र सद्भावात् अनैकान्तिकत्वात् इति प्रथमदोषः अनैकान्तिकता भवदुक्त विवरणकारोक्त अनुमानस्य ज्ञायते वा एवम् एकः दोषः व्यर्थञ्च इति स्वप्रागभावव्यतिरिक्त इति विशेषणं व्यर्थम् अपरः दोषः साध्ये प्रागभावव्यावृत्त्यर्थं प्रागभावव्यतिरिक्त इति विशेषणं वस्त्वन्तरे उपात्तं परन्तु तद्व्यर्थम् इत्युच्यते कुतः इति चेत् स्वनिवर्त्यत्वविशेषणेनैव प्रागभावस्यापि व्यावृत्तिर्भवति यतोहि यदा प्रमाणज्ञानमुत्पद्यते तदा प्रागभावोऽपि प्रमाणज्ञानेनैव निवृत्तो भवति किल तर्हि स्वप्रागभावव्यतिरिक्त इति विशेषणम् अतिरिक्तं कुतः स्वं प्रमाणज्ञानं भवति किल न स्वनिवर्त्यत्वविशेषणेन प्रागभावः अपि
न हि भावः स्वप्रागभावनिवर्तकः। पश्यतु तत्र वाक्यमेव अस्ति कुत्रत्र स्वप्रागभावव्यतिरिक्त इति विशेषणं व्यर्थं स्वनिवर्त्यविशेषणेनैव तद्व्यावृत्तेः। न हि भावः स्वप्रागभावनिवर्तकः। इदानीं पश्यतु वस्त्वन्तरमित्यनेन स्वनिवर्त्यवस्त्वन्तरमिति किल उच्यते भवद्भिः। तर्हि स्वनिवर्त्यं यद्वस्त्वन्तरमित्युक्ते प्रागभावः स्वीकर्तुमेव न शक्यते तत्र, यतोहि प्रागभावस्य भावेन निवृत्तिर्नास्ति। स्वनिवर्त्यवस्त्वन्तरमित्यनेन भाव एव स्वीकर्तव्यः भवति। न भवति प्राग पश्यतु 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 इदानीं घटस्य प्रागभावः घटेन निवर्त्यः इति केनापि वक्तुं शक्यते वा? एवं तथा वक्तव्यं वा? घटोत्पत्त्या प्रागभावः नष्टः इति घटस्य भावत्वमस्ति, भावस्य अभावनिवर्तकत्वम् अङ्गीकर्तव्यं वा? यत्र कुत्रापि भावः अभावनिवर्तकः दृष्टो वा? प्रतीतिरस्ति वा? तस्मादेव तत्र किं भवति? उत्पत्तिरूपक्रिया अभावनिवर्तिका इति उच्यते। न भावः, भावस्य उत्पत्तिरूपक्रिया भवति किल, सा क्रिया अभावस्य निवर्तिका भवति। तत्रैव उच्यते पश्यतु, अपि तु भावोत्पत्तिरेव तत्प्रागभावनिवर्तिका, न भावः। न हि भावः स्वप्रागभावनिवर्तकः, अपि तु भावोत्पत्तिरेव इत्यस्य भावोत्पत्तिरूपक्रिया तत्प्रागभावनिवर्तिका दृष्टा। भाव अभावयोः सह अवस्थान विरोधात्, विरोधः अस्ति भावाभावयोः, सह अवस्थितिर्न भवति किल। एवञ्च अतः स्वनिवर्त्यविशेषणेनैव स्वप्रागभावव्यावृत्तेः व्यर्थं स्वप्रागभाव अतिरिक्त इति विशेषणं स्पष्टतया लिखितमस्ति। ज्ञातं वा? उत्तरत्र किंच सत्य तथाविध वस्तुपूर्वकत्वे साध्ये सिद्ध साधनम्, अनिर्वचनीय तथाविध वस्तुपूर्वकत्वे साध्ये साध्य विकलो दृष्टान्तः। पूर्वकत्वे साध्ये साध्य विकलो दृष्टान्तः। अविशेषित तथाविध वस्तुपूर्वकत्वे साध्ये अप्रसिद्ध विशेषः। प्रामाणिक अप्रामाणिकयोः साधारण धर्मस्यापि अप्रामाणिकत्वात्। पश्यतु, इदानीं विकल्पत्रयं भवद्भिः किमुक्तं? स्वप्रागभावव्यतिरिक्तं स्वनिवर्त्यं स्वविषय आवरणभूतं स्वदेशगतं यद्वस्त्वन्तरं तत्पूर्वकत्वम् इति साध्यं किल। तत्र वस्त्वन्तरपूर्वकम् इति वर्तते किल। तादृशवस्त्वन्तरपूर्वकत्वम् इत्यत्र विकल्पत्रयं क्रियते। सत्यवस्त्वन्तरपूर्वकत्वं साध्यते वा, अनिर्वचनीयवस्त्वन्तरपूर्वकत्वं साध्यते वा, अविशेषितवस्तुपूर्वकत्वं साध्यते वा इति विकल्पत्रयम्। तर्हि तत्र सत्यवस्त्वन्तरपूर्वकत्वम् इति प्रथमपक्षः यदि सम्मतः तर्हि सिद्धसाधनता। यतोहि सत्य तथाविध वस्तुपूर्वकत्वे साध्ये सिद्धसाधनता। कथं? पश्यतु, तत्र मन्त्रालये प्रभुपादेरेव उक्तं
सत्य भावरूप अज्ञानस्य अस्माभिरपि अंगीकारः परन्तु भावरूप अज्ञानस्य सत्यत्वं मायावादिभिः नाङ्गीक्रियते इदानीं विकल्पे प्रथमपक्षः सत्य वस्तुन्तरपूर्वकत्वम् इति वा इति प्रथमपक्षः तस्य अंगीकारे सिद्धसाधनता अस्माभिः उद्भाव्यते तथा नास्ति अस्माभिः अनिर्वचनीय वस्तुन्तरपूर्वकत्वमेव साध्यते इति उच्यते इदानीं सिद्धसाधनता वक्तुं न शक्यते अनिर्वचनीय तथाविध वस्तुपूर्वकत्वं यदि साध्यते तर्हि साध्यविकलः दृष्टान्तः दृष्टान्तः कः अनुमानस्य अंधकारे प्रथमोत्पन्न प्रदीप प्रभावत् इति किल उक्तं तत्र अनिर्वचनीय पश्यतु अनिर्वचनीय पूर्वकत्वं नास्ति तमः पूर्वकत्वम् अस्ति तमसः अनिर्वचनीयत्वं वा तमसः एतावत्पर्यन्तम् अनिर्वचनीयत्वमेव अप्रसिद्धम् एवञ्च साध्ये अनिर्वचनीय वस्तुपूर्वकत्वं साध्यमिति यदि उच्यते तर्हि दृष्टान्तः साध्यविकलम् तथा नास्ति अविशेषित वस्तुपूर्वकत्वम् अस्माभिः अभिप्रेतम् अविशेषित इत्येव किञ्चित् विशेषण विशिष्टं वस्तुन्तरमिति न उच्यते अस्माभिः केवलम् अविशेषितम् इति न केनापि विशेषणयुक्तं वस्तुन्तरमिति न उच्यते साध्यभूतं वस्तुन्तरं न केनापि विशेषणेन पूर्वकं किन्तु अविशेषितम् एवं रीत्या यदि साध्यते चेत् तर्हि अप्रसिद्धविशेषणता पश्यतु तर्हि को दोषः अप्रसिद्धविशेषणता ज्ञायते वा अप्रसिद्धत्वं कथम् उपपादनीयं किल उपपादयितुमेव उक्तं प्रामाणिक अप्रामाणिकयोः साधारणधर्मस्य अप्रामाणिकत्वात् अनिर्वचनीयस्य केनापि प्रमाणेन अप्रमितत्वात् नहि शशविषाण गोविषाणयोः विषाणत्वसामान्यम् अस्ति एतावत्पर्यन्तं ज्ञानप्रतिबन्धक पापस्य असिद्धतया सिद्धसाधनत्वञ्च उपपादनं कृतम् अप्रसिद्धत्वम् उपपादितम् भवद्भिः अभिमतं यद् अज्ञानमस्ति तस्य भवद्भिः अनिर्वचनीयत्वमेव इष्टमस्ति परन्तु अत्र साध्ये अविशेषित वस्तुपूर्वकत्वमात्रम् उच्यते दृष्टान्तीभूते अंधकारे प्रथमोत्पन्न प्रदीप प्रभायां वस्तुपूर्वकत्वम् इत्यनेन तमः पूर्वकत्वम् अस्ति तादृश तमसस्तु अनिर्वचनीयत्वं नास्ति एवञ्च अनिर्वचनीयत्व अभावेपि तत्र तमसः पूर्वकत्वं वक्तव्यमस्ति एवञ्च प्रामाणिकं तमः अप्रामाणिकं नाम अनिर्वचनीयम् अज्ञानम् तयोः साधारणधर्मः अप्रामाणिक एव भवति वा न वा प्रामाणिक अप्रामाणिकयोः साधारणधर्मः अपि अप्रामाणिक एव भवति अनिर्वचनीयस्य केनापि प्रमाणेन अप्रमितत्वादेव साधारणधर्मः अप्रामाणिकः भवति भो नहि शशविषाण गोविषाणयोः विषाणत्व सामान्यम् अस्ति वा न वा नास्त्येव किल एवञ्च प्रकृते साध्यमाने वस्त्वन्तरे साध्यरूप वस्त्वन्तरपूर्वकत्वरूप साध्य घटिकीभूत वस्त्वन्तरे प्रामाणिक अप्रामाणिकयोः साधारणधर्मस्य अप्रामाणिकत्वात्
अविशेषितवस्तुपूर्वकत्वं साध्यते चेत् अप्रामाणिक एव भवति तत्। एवञ्च तादृशवस्तुपूर्वकत्वसाधने पुनः अप्रसिद्धविशेषणता भवति वा न वा? अप्रामाणिकवस्तुपूर्वकत्वम् इत्येव भवति। एवञ्च अप्रामाणिकवस्तु इत्युक्ते अप्रसिद्धमेव तत्। तस्मादेव अस्माभिः उद्भावितम् अप्रसिद्धविशेषणत्वम्। ज्ञातं वा? एवं वक्तव्यं तत्र। एवं दोषान्तरञ्च आह। दोषान्तरमपि उच्यते। ज्ञानप्रतिबन्धकपापस्य असिद्धतया सिद्धसाधनत्वञ्च। पश्यतु। सिद्धतया मयैव समीचीनतया न पठितं। सिद्धतया पश्यतु। सिद्धसाधनता उच्यते। एवं भवद्भिः साध्यं किं कृतं? स्वप्रागभावव्यतिरिक्तं स्वनिवर्त्यं स्वविषय आवरणरूपं स्वदेशगतं वस्त्वन्तरमिति उक्तं किल? एवञ्च स्वनिवर्त्यं यद् वस्त्वन्तरमित्युक्ते पापः। एवञ्च तस्य ज्ञानप्रतिबन्धकत्वं सिद्धमस्ति। सर्वेषां ज्ञानानां प्रतिबन्धकं किञ्चित् पापः अस्ति वा न वा? एवञ्च पापस्य साधारणप्रतिबन्धकत्वात्। एवञ्च तादृशपापमादाय अत्रापि तत्पूर्वकत्वं प्रमाणज्ञानस्य सिद्धमेव इति सिद्धसाधनता। एवं स्वनिवर्त्यत्वं भवति, स्वविषय आवरणञ्च भवति। पापस्य आत्मवृत्तित्वम् अंगीकृत्य क्रियते किल? पुण्यपापयोः आत्मवृत्तित्वमेव किल? अदृष्टादीनाम् आत्मवृत्तित्वमेव अंगीकृतम्। एवञ्च सिद्धसाधनता। पापमादाय सिद्धसाधनता। ज्ञाननिवर्त्यत्वस्य तस्यापि ज्ञाननिवर्त्यत्वात् तस्यापि स्वनिवर्त्यत्वं विशेषणम् अस्ति इति कृत्वा ज्ञाननिवर्त्यत्वात् तस्यापि इति साधितम्। ज्ञातं वा? विवरणोक्तम् अनुमानं सिद्धसाधनता दुष्टं, विवरणोक्तम् अनुमानम् अनैकान्तिकता दुष्टं, विवरणोक्तम् अनुमानम् अप्रसिद्धविशेषणता दोष दुष्टं, विवरणोक्तम् अनुमानं स्वप्रागभाव व्यतिरिक्तत्व विशेष व्यर्थ विशेषणयुक्तम्। स्वप्रागभाव व्यतिरिक्त इति व्यर्थ विशेषणयुक्तम्। एवं साध्यवैकल्यञ्च साध्यविकलदोषदुष्टञ्च। ज्ञातं वा? एतादृशदोषदुष्टत्वात् इदमनुमानम् अज्ञानसाधकं न भवति इत्यर्थः। तत्र लिखितमस्ति मंत्रालये प्रभुपादैः ज्ञानं प्रति पापस्य प्रतिबन्धकत्वं कथमिति भवता पृष्टं किल? ज्ञानेन निवर्त्यं कथं भवति इत्यपि पृष्टं। पापस्य तत्र किमपि लिखितमस्ति। पश्यतु स्मृतिवाक्यं। ज्ञाननिवर्त्यत्वे तु विवादात् आह। पापस्य ज्ञाननिवर्त्यत्वे विवादादाह ज्ञानेति। पश्यतु। अग्निचित् कपिला सत्रं राजा भिक्षुर्महोदधिः दृष्टमात्रा पुनन्ते ते तस्मात् पश्येत नित्यशः। अंडरलाइन करोतु। यत्र कुत्रापि अग्निचित् दर्शनं भवति चेत्, यज्ञकुण्डस्थ अग्निचितः दर्शनं भवति चेत् अस्माकं पापनिवृत्तिर्भवति। कदाचित् प्रातःकाले कपिलगोदर्शनं भवति चेदपि पापनिवृत्तिर्भवति। कदाचित् सत्रं दृश्यते चेत्, ज्ञानसत्रं वा किमपि सत्रम् अस्माकं दर्शनं भवति चेत् सत्रस्य पापनिवृत्तिर्भवति।
राजा प्रातःकाले यदा कदाचित् वा राजदर्शनं भवति चेत् पापनिवृत्तिर्भवति। भिक्षुदर्शनं भवति चेत् पापनिवृत्तिर्भवति। भिक्षुदर्शनं यदि महोदधिः नाम समुद्रदर्शनं भवति चेदपि पापनिवृत्तिर्भवति। पश्यतु तस्य अर्थः दृष्टमात्राः एते पुनन्ति। एते सर्वे दृष्टमात्राः एव पुनन्ति। दृष्टमात्राः इत्युक्ते दर्शनेन इत्यर्थः। तस्मात् नित्यशः पश्येत इति स्मृतिः वर्तते। एवञ्च एतादृशस्मृत्या अग्निचित् कपिलादि दर्शनस्य दुरितादिनिवर्तकत्वस्य एवं सेतुं दृष्ट्वा समुद्रस्य ब्रह्महत्यां व्यपोहति इति सेतुदर्शनस्य ब्रह्महत्यादि पापनिवर्तकत्वस्य च प्रसिद्धत्वात् स्वनिवर्तित्वविशेषणं पापे भवत्येव। तत्रैव विचारान्तरमपि मंत्रालय प्रभुपादैः कृतमस्ति। कथं पापस्य दर्शनादिना निवृत्तिः इति। ननु सेतुदर्शनस्य सेतुविषयज्ञाननिवृत्तिद्वारेण स्वजन्य अदृष्टद्वारेण वा ब्रह्महत्यादिनिवर्तकत्वं न साक्षात् दर्शनस्यैव पापनिवर्तकत्वम् इति तत्र प्रश्नः। प्रकृते च साक्षात् ज्ञाननिवर्त्यत्वं विवक्षितम् इति चेत् मैवं वोचः। सेतुदर्शनेन युगपदज्ञान ब्रह्महत्योर्द्वयोरपि निवृत्तिसम्भवात्। अंडरलाइन करोतु। सेतुदर्शनेन युगपदज्ञान ब्रह्महत्योर्द्वयोपि निवृत्तिसम्भवति मंत्रालय प्रभुपादानाम् आशयः। तस्मात् रामसेतुदर्शनमात्रेणैव अज्ञाननिवृत्तिर्भवति। तस्मादेव रामसेतुयात्रा कर्तव्या। ब्रह्महत्यानिवृत्तिरपि दर्शनमात्रेण। ब्रह्महत्यायाः सेत्वज्ञान अनुपादानत्वेन अज्ञाननिवृत्त्या ब्रह्महत्यादिनिवृत्तिः इत्यस्य असम्भवदुक्तिकत्वाच्च। पश्यतु, ब्रह्महत्या भवति किल, तस्याः सेत्वज्ञान अनुपादानत्वेन ब्रह्महत्यायाः अज्ञान उपादानत्वमस्ति वा? उपादानत्वमस्ति वा? नास्ति किल। ब्रह्महत्या पापस्य अज्ञाननिव उपादानत्वम् अङ्गीकर्तव्यं वा? नास्ति। सेत्वज्ञान अनुपादानत्वेन अज्ञाननिवृत्त्या ब्रह्महत्यानिवृत्तिः इति मायावादिनाम् आशयः आसीत्। तथा नास्त्येव। साक्षात् ब्रह्महत्यायाः एव निवृत्तिर्भवति। सेतुदर्शनस्य पश्यतु, सेतुदर्शनेन सेत्वज्ञाननिवृत्तिः अज्ञाननिवृत्तिद्वारा अज्ञानकार्यभूत ब्रह्महत्यानिवृत्तिः इति मायावादिनाम् आशयः। परन्तु असम्भवदुक्तिकत्वात् इति उक्तं मंत्रालय प्रभुपादेन। एतद् असम्भावितं। नाम ब्रह्महत्यायाः अज्ञानेन उत्पत्तिरेव नास्ति। ब्रह्महत्या पापः ब्रह्महननेन भवति। ब्रह्मणः हननेन भवति। ब्राह्मणहननं येन क्रियते, ब्राह्मणहननं येन क्रियते तस्य ब्रह्महत्या पापः भवति, न तत्र अज्ञानप्रवेशः। सेतुदर्शनं क्रियते चेत् ब्रह्महत्या पापः निवृत्तो भवति, तावदेव। न तत्र अज्ञानस्य अवकाशः अस्ति। ज्ञायते वा? तस्मादेव असम्भवदुक्तिकत्वाच्च इत्युक्तम्। यद्यपि अदृष्टद्वारेण इति तदपि न साधनीयः। सेतुदर्शनेन अदृष्टोत्पत्तिर्भवति इति मीमांसकानाम् आशयः। अदृष्टद्वारा ब्रह्महत्या निवृत्तिर्भवति इति मीमांसकानाम् आशयः। तदपि न साधनीयः इति उच्यते। पश्यतु, कुतः?
ಸೇತುದರ್ಶನ ಅನಂತರಮೇವ ಬ್ರಹ್ಮಹತ್ಯಾದಿ ನಿವೃತ್ತಿ ಸಂಭವೇ ತಸ್ಯ ಅದೃಷ್ಟ ದ್ವಾರಕತ್ವ ಕಲ್ಪನೆ ಮಾನಾಭಾವಾತ್. ಜ್ಞಾಯತೆ ಕಿಲ? ಸೇತುದರ್ಶನೇನ ಸಾಕ್ಷಾತ್ ಬ್ರಹ್ಮಹತ್ಯಾ ನಿವೃತ್ತಿರೇವ ಭವತಿ. ನ ತತ್ರ ಮಧ್ಯೆ ನ ತತ್ರ ಮಧ್ಯೆ ಅದೃಷ್ಟಸ್ಯ ದ್ವಾರತ್ವಂ ಕಲ್ಪನೀಯಂ. ನ ಭವತ್ಯೇವ ದರ್ಶನ ಮಾತ್ರೇಣೈವ ಬ್ರಹ್ಮಹತ್ಯಾ ನಿವೃತ್ತಿಃ. ಅನ್ಯಥಾ ಪಶ್ಯತು ಅದೃಷ್ಟಸ್ಯ ದ್ವಾರತ್ವಂ ಯದಿ ಕಲ್ಪ್ಯತೆ ತರ್हि ಸ್ಮೃತಿವಾಕ್ಯೆ ದೃಷ್ಟ ಮಾತ್ರಾಃ ಇತಿ ವರ್ತತೆ ಕಿಲ. ಮಾತ್ರ ಶಬ್ದಸ್ಯ ಕಿಂ ಅರ್ಥಃ ಅರ್ಥಕ್ಕಃ? ದೃಷ್ಟ ಮಾತ್ರಾಃ ಪುನಂತಿ ಇತಿ ವರ್ತತೆ ಕಿಲ. ದೃಷ್ಟ ಮಾತ್ರಾಃ ಪುನಂತಿ ಇತಿ ಸೇತುಂ ದೃಷ್ಟ್ವಾ ಪಾಪ ನಿವೃತ್ತಿಃ ಇತಿ ಶ್ರುತ ದರ್ಶನ ತ್ಯಾಗೇನ ತಜ್ಜನ್ಯ ಅದೃಷ್ಟಸ್ಯ ನಿವರ್ತಕತ್ವ ಕಲ್ಪನೆ ತರತಿ ಶೋಕಮಾತ್ಮವಿತ್ ಇತಿ ತದಾ ವಿದ್ವಾನ್ ಪುಣ್ಯ ಪಾಪೆ ತದಾ ವಿದ್ವಾನ್ ನಾಮ ರೂಪಾತ್ ವಿಮುಕ್ತಃ ಇತ್ಯಾದಿ ಶ್ರುತಸ್ಯಾಪಿ ಜ್ಞಾನಸ್ಯ ತ್ಯಾಗೇನ ತಜ್ಜನ್ಯ ಅದೃಷ್ಟಸ್ಯೈವ ಅಜ್ಞಾನ ನಿವರ್ತಕತ್ವಂ ಕಲ್ಪ್ಯಂ ಸ್ಯಾತ್. ಜ್ಞಾಯತೆ ವಾ? ವೆರಿ ಗುಡ್ ವೆರಿ ಗುಡ್ ವೆರಿ ಗುಡ್. ಸಮೀಚೀನತೆಯ ಅವಗತಂ ವಾ? ತಸ್ಮಾತ್ ಸರ್ವತ್ರಾಪಿ ದರ್ಶನ ಮಾತ್ರೇಣ ನಾಮ ಅದೃಷ್ಟಾದೀನಾಂ ದ್ವಾರತ್ವ ಕಲ್ಪನಂ ಪರಿತ್ಯಾಜ್ಯಂ ದರ್ಶನಸ್ಯೈವ ಸಾಕ್ಷಾತ್ ಪಾಪ ನಿವರ್ತಕತ್ವಂ ಅಂಗೀಕರ್ತವ್ಯಂ. ಜ್ಞಾಯತೆ ವಾ? ಅಸ್ತು. ವಾಕ್ಯಾनि सन्ति उच्यते वा? तत्र पश्यतु मंत्रालय पूर्वपादैः समीचीनतया अत्रैव लिखितं, न कुत्रापि लिखितं एतादृशरीत्या तैः. ननु अथापि न ज्ञानत्वेन सेतुदर्शनादेः ब्रह्महत्यादि निवर्तकत्वं किन्तु विहितक्रियात्वेन इति. मीमांसकानामेव इदमपि विहितक्रिया वर्तते. तादृशविहितक्रिया येन क्रियते तादृशविहितक्रियात्वेनैव पापनिवर्तकत्वं न सेतुदर्शनमात्रस्य इति. काश्चन क्रियाः सेतुदर्शने विहिताः सन्ति. तादृशविहितक्रियात्वेनैव सेतुदर्शनादेः ब्रह्महत्यानिवर्तकत्वं नास्ति, ज्ञानत्वेन क्रियात्वेन वर्तते इति. इदानीं सेतुदर्शने धर्मद्वयमस्ति, ज्ञानत्वं विहितक्रियात्वञ्च. नाम यस्मिन् पुरुषे सेतुदर्शनमस्ति तस्मिन्नेव पुरुषे विहितक्रिया अपि वर्तते. इदानीं सेतुदर्शनस्य ज्ञानत्वेन ब्रह्महत्यानिवर्तकत्वम् अङ्गीकर्तव्यं वा विहितक्रियात्वेन ब्रह्महत्यानिवर्तकत्वम् अङ्गीकर्तव्यं वा इति विकल्पः. स च पुरुषः विहितक्रियां करोति. सेतुदर्शनवतः पुरुषस्य विहितक्रियात्वात् तस्य ब्रह्महत्यानिवृत्तिर्भवति इत्याशयः. न ज्ञानत्वेन इति पुनः विकल्पः. तस्य उत्तरमुच्यते. पश्यतु, प्रकृते च ज्ञानत्वेन तन्निवर्त्यत्वं विवक्षितम् इति चेत् न कुतः ब्रह्मज्ञानस्यापि तर्हि विहितक्रियात्वेनैव अज्ञाननिवर्तकत्वम् अङ्गीक्रियताम् न तु ज्ञानत्वेन इति स्वचत्वात् आस्तां विस्तरः इति लिखितं मंत्रालये प्रभुपादे. ज्ञायते किल? तर्हि ब्रह्मज्ञानवतः पुरुषस्यापि तादृशज्ञानस्य विहितक्रियात्वेनैव अज्ञाननिवर्तकत्वम् अङ्गीक्रियतां. नाम कुतः ज्ञानत्वेन? यथा ब्रह्मज्ञानस्य ज्ञानत्वेन अज्ञाननिवर्तकत्वम् अङ्गीक्रियते तथैव सेतुदर्शनादेः अपि ज्ञानत्वेनैव पापनिवर्तकत्वम् अङ्गीकर्तव्यम् इत्याशयः. एवञ्च प्रकृते स्वनिवर्त्यत्वविशेषणं साक्षात् स्वनिवर्त्यत्वं विवक्षितं चेदपि पापस्य साक्षात् स्वनिवर्त्यत्वात् नाम दर्शनेनैव साक्षात् निवर्त्यत्वात् पापस्य वस्त्वन्तर शब्देन स्वनिवर्त्य वस्त्वन्तरं पापः
तत्पूर्वकत्वं प्रमाणज्ञानस्य वर्तते इति कृत्वा सिद्धसाधनता अस्त्येव। ज्ञातं वा? अवगतम्? उत्तरत्र किञ्च हेतुविचारः एतावत्पर्यन्तं विवरणोक्त अनुमाने साध्यविचारः प्रस्तुतः सञ्जातश्च साध्यविचारः सञ्जातश्च सञ्जातः इत्युक्ते समाप्तः इत्यर्थः सञ्जातश्च इदानीं हेतुविचारः हेतुः कः अप्रकाशित अर्थप्रकाशकत्वम् इति वर्तते पश्यतु तत्र प्रश्नः किमिदं प्रकाशकत्वं नाम ज्ञापकत्वं वा ज्ञापक किमस्ति तत्र ज्ञापक आप्यायकत्वं वा ज्ञानत्वं वा पश्यतु ज्ञापकत्वं ज्ञापक आप्यायकत्वं ज्ञानत्वम् इति विकल्पत्रयम् तत्र ज्ञापक आप्यायकत्वम् इत्यस्य मन्त्रालय प्रभुपादैः तत्र लिखितमस्ति ज्ञान हेतु सहकारित्वम् इत्यर्थः तस्य अर्थविवरणं ज्ञापक आप्यायकत्वम् इत्यस्य ज्ञान हेतु सहकारित्वम् इत्यर्थः एवञ्च विकल्पत्रयमस्ति द्वितीयविकल्पस्य च अर्थः लिखितः ज्ञापक आप्यायकत्वं ज्ञान हेतु सहकारित्वम् इत्यर्थः तत्र आद्यः पक्षः ज्ञापकत्वमेव ज्ञानकरणत्वं वा ज्ञानकरणत्वं वा ज्ञानहेतुमात्रत्वं वा इति प्रथमपक्षे विकल्पद्वयं भवति पुनः तत्र आद्यपक्षे दोषः चक्षुरादौ व्यभिचारात् इति समीचीनतया अवगम्यते वा एवमेवं कण्ठशोषणं भवति अत्र मध्याह्ने उच्यते